जय श्री कृष्ण। तो आज हम गीता के 12वां अध्याय का पठन करने वाले हैं। ओम श्री परमात्मने नमः। श्रीमद् भागवत गीता अथ 12ोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरं व्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्युपेतास्ते मे युक्ततमा मताः। ये त्वक्षरं निर्दश्यं व्यक्तं पर्युपासते सर्वत्र गमचिन्तश्च कूटस्थमञ्चलं ध्रुवं सन्नियेन्द्रियङ्ग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतैः रताः। क्लेशोऽधिकतरस्तेषां व्यक्तं तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःख मय्यावेशितचेतसां मय्येव मनः मयि बुद्धिनिवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशय। अथ चिन्तं समाधातु न शक्नोषि मयि स्थिरम् अभ्यासयोगेन तत्तो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्करं परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथ तेऽप्यशक्तोऽसि कर्तुं माघोन्मत्तः सर्वकर्मफलत्यागं ततः कुर्वन्यतात्मवान्। श्रेयो हि ज्ञानाभ्यासाज्ञानाद् विशेष्यते ध्यानात् कर्मफलत्यागाच्च निरन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्मनो निरहङ्कारः